ॐ प्रणतोहं जरणाम्बिकां करणशत्पुष्पेक्षुपाशाङ्कुशं वरदा श्रीधृतशङ्खचक्रमभयुं वैफेरुकं कुण्डलं जलजान्तस्थितपादपद्मयुगलां भस्मत्त्रिपुण्डैरुहृतां निरतं हृद्यवराग्रहादजननीं श्रीचक्ररूपां भृशं ॐ शरण्याय विद्महे चरणाम्बिकाय धीमहि तन्नः शक्तिप्रचोदयात् काम्या कामकलारूपा कदम्बकुमलारूपा कदम्बकुसुमप्रिया सिन्धूरारुणविग्रहान् प्रणयनां भाधिक्य मोहत्ताराणायकसे कृपां स्मृतमुखीं मापि नवक्षोरुहाम्

सर्वालकारयुक्ताकतम भैयद भक्त नम राीद्यामूर्ति सकलसुरुतापत्धात्रत्रत्री सकुंकुमी सूरीकां समक्षकोशाकुशा अशेषजनमोिनी अरुणमा जुशोजुरां जपाकुशुरा जप विधौ सुरे కదంబ కుసుమం ఈరోజు వికసించడం జరిగినటువంటిది శ్రీ చాంద్రమాణ నామ సంవత్సర మార్గశీర్ష మాసంలో ఈరోజు తిది చవితి शुक्रवार अम्मवारी यापस शरणियामहे चरणाबिका दिन तन शक्ति प्रचोदया श्री ह्री ईं क्ली सौ